गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः. सो अत्र दिशाम् अन्तः इत्यवोचत्. नो दिशाम् अन्त्यः अनन्तरं तत् शीर्षिकां पठामि. प्राणाभिमानरहितानां संसर्गो निषिद्धः. प्राणाभिमानं यस्य नास्ति इत्युक्ते प्राणोपासकः इत्युक्ते भगवदुपासकः यो समष्टिभावेन न तु सकामतया निष्कामतया समष्टिभावेन परमात्मनः उपासनं सगुणब्रह्मणः उपासनं यः करोति तैः सह संपर्कः तैः सह संसर्गः अनुमतः. तैरेव तादृशैरेव संपर्कं कुर्यात्. किन्तु प्राणोपासनरहितः यो प्राणोपासनरहितः तैः सह संपर्कं न कुर्यात्. तद्भाष्यं पुनः पठामि. तत्र गमयित्वा तद्दिशाम् अन्तः गमयित्वा आसां देवतानां पाप्मनः इति द्वितीया बहुवचनं विन्यदधात् विविधं न्यग्भावेन अदधात् स्थापितवती प्राणदेवता. प्राणात्म अभिमानशून्येषु अंत्यजेषु कुत्र स्थापितमित्युक्ते प्राणात्म अभिमानमित्युक्ते तादात्म्यम् उपासनाजन्य तादात्म्यम् उपासनाजन्य प्राणात्म अभिमानरहितेषु अंत्यजेषु इति सामर्थ्यम्. इंद्रिय संसर्गजो हि तत्र स्थानं दिशाम् अन्तः इत्युक्ते स्थानम् इति वक्तव्यं. जनेषु इति किमर्थमुक्तम्? दिशाम् अन्तः अन्तः इति तु स्थानं भवति खलु इत्युक्ते न. इन्द्रियसंसर्गजो हि सः पाप्मा अथवा मृत्युः कुत्र भवति? इन्द्रियसंसर्गेणैव इन्द्रियसंसर्गे एव प्राणः अथवा मृत्युर्भवति इति प्राण्याश्रयता अवगम्यते. प्राणिनः एव आश्रित्य वर्तते. तस्मात् तम् अन्त्यं जनं ज्ञेयात्. तत्र तं न गच्छेत् इत्युक्ते जनं न गच्छेत्. अन्त्यं जनं न गच्छेत्. अन्त्यमित्युक्ते प्राणोपासनरहितजनं न गच्छेत्. प्राणोपासनरहितजनाः एव सर्वत्र भवन्ति. लौकिकाः यद्यपि लौकिकाः धर्मात्मानः लौकिकाः एव भवन्ति. ಅಂದರೆ ಸಕಾಮಕರ್ಮಿನೋಪಿ ಲೌಕಿಕಾಃ ತೇಷಾಂ ಪ್ರಾಣೋಪಾಸನಂ ನಾಸ್ತಿ. ಲೌಕಿಕಾಃ ನ ಗಚ್ಚೇತ್ ಅಂದರೆ ಸಂಭಾಷಣ ದರ್ಶನಾದಿಭಿಃ ನ ಸಂಸೃಜೇತ್. ಸಂಭಾಷಣಂ ಲೌಕಿಕಮಾತ್ರಂ ಕುರ್ಯಾತ್ ಕಿಂತು ತನ್ನ ಮಟ್ಟ ತನ್ನ ಲೆವೆಲ್ ಇತಿ ನ ಕುರ್ಯಾತ್. ತನ್ನ ಲೆವೆಲ್ ಇತ್ಯುಕ್ತೆ ನಾವು ಬಾಲೈಃ ಸಹ ಸೇವಕೈಃ ಸಹ ವ್ಯವಹಾರಕಾಲೇನ लौकिकविषयानेव आलप्य त्यजामः. किन्तु अस्माकम् उपासनं यदस्ति तत् उपासनस्य प्रतिकूलतया न कुर्यात्. पूर्वपक्षेण कुर्यात् किन्तु सिद्धान्तवत् अस्मत् उपासना समानतया विचारं वाच न कुर्यात्. अस्मत् उपासना समानं न भवति लौकिकानाम्. आधुनिकविद्या यदस्माकं धर्मः अथवा शास्त्रं वा उपदिशति धर्म उपासनं ज्ञानं तत् समानतया वैदेशिकबुद्धिः वैदेशिकज्ञानम् आनीय उपदिश्यते. एकोनमिक्स् वा सामाजिकशास्त्रं वा तत्सर्वम् अस्मत् शास्त्रस्य विरोधितया आनीय उपदिश्यते. तत् समानकक्षतया. तस्य समानकक्षा नास्ति. आधुनिक किमुच्यते संविधानं धर्मस्थाने स्थापयित्वा धर्मस्य स्थानं संविधानस्य अनुष्ठानेन धर्मम् अनुष्ठितं भवति इति वदन्ति. धर्मेण समानताम् आनयन्ति. भोगपरायणता एव अस्मत् शास्त्रे या विवाहव्यवस्था अस्ति पतिपत्न्योः सम्बन्धः तत्तु लौकिकसम्बन्धेन समानतां कृत्वा लौकिकनियमः एव विवाहवत् कुर्वन्ति.
लौकिक यत्र ऊढापत्नी अन्या, उदाहरणं ददामि, ऊढापत्री अन्या, किन्तु सामान्येन सहजीवनं कुर्वन्ति, सहजीवनेन पत्नी न भवति, किन्तु आधुनिकनियमः इत्युक्ते न्यायशासनम्, आधुनिकन्यायशासनं सहजीवनमपि विवाहसमानतया परिगणयन्ति। तेन किं भवति, विवाहस्य पवित्रता नष्टा भवति। एवं न कुर्यात्। लौकिकसहजीवनेन पूर्वकाले यदि कयाचित् स्त्रिया सह जीवति, सः पत्नी समान अधिकारो न भवति। शास्त्रीयकर्मसु सम्पत्तौ अधिकारो न भवति। तया सह पुत्राः जाताः चेदपि ते पुत्राणामपि सम्पत्तौ अधिकारो न भवति। शास्त्रपूर्वकं मन्त्रपूर्वकं यया विवाहो भवति सा एव पत्नी भवति। यज्ञयागादिशास्त्रकर्मसु श्राद्धादिकर्मसु तस्याः एव अधिकारः। सम्पत्तौ पुत्राः अपि ते एव पुत्राः परिगण्यन्ते, अन्यपुत्राः पुत्राः न परिगण्यन्ते। पुत्राः इत्युक्ते शास्त्रीयकर्मसु अधिकारो नास्ति। अनेन किं भवति, सहजीवनं निन्दितं कृत्वा, सहजीवनं निन्दां प्राप्य जनानां त्याजने प्रोत्साहो भवति। किन्तु आधुनिकनियमशास्त्रं, आधुनिकनियमसंविधानं सहजीवनमपि विवाह एव। तस्याः अपि मनोभृतिः विवाहविच्छेदे सति मनोभृतिर्दातव्या, सम्पत्तौ भागः दातव्यः, तेन जातः पुत्रोऽपि पुत्रो भवति। एवं चेत् विवाहव्यवस्थायाः शास्त्रीयता धर्मबद्धता नश्यति। ಅಂದರೆ ಭೋಗಬುದ್ಧ್ಯ ಕೃತ ಸಂಬಂಧೋಪಿ ಮಂತ್ರಕೃತ ಸಂಬಂಧವತ್ ಶಾಸ್ತ್ರಕೃತ ಸಂಬಂಧವತ್ ಸಮಾನತಾಂ ಪ್ರಾಪ್ನೋತಿ। ಅಯಂ ದೋಷಃ। ಏತಾದೃಶ ಸಂಭಾಷಣಂ ನ ಕುರ್ಯಾತ್। ಸಂಭಾಷಣಮಿತ್ಯುಕ್ತೆ ಆಧುನಿಕ ವಿದ್ಯಾ ಸರ್ವಮಪಿ ಅಸ್ಮತ್ ಧರ್ಮಸ್ಯ ನಾಶಕಃ ಏವ, ಧರ್ಮನಾಶಕ ವಿದ್ಯಾ ಏವ। ತಂ ಧರ್ಮನಾಶಕ ವಿದ್ಯಾಂ ನ ಪಠೇತ್ ಇತ್ಯರ್ಥಃ। ಅಥವಾ ಪಠತಿ ಚೇತ್ ಪೂರ್ವಪಕ್ಷತ್ವೇನ ಪಠೇತ್। ಯಥಾ ಮಮ ಬಾಲ್ಯಕಾಲೆ ವಿದ್ಯಾಲಯಂ ಗತ್ವಾ ಯತ್ ಪಠಿತಂ ಯದ್ಯತ್ ಅಸ್ಮತ್ ಶಾಸ್ತ್ರವಿರುದ್ಧಮುಕ್ತಂ ತಸ್ಮಿನ್ ಮಮ ವಿಶ್ವಾಸ ಏವ ನಾಸೀತ್। ಲೌಕಿಕಾಃ ಯತ್ಕಿಮಪಿ ವದಂತಿ ತತ್ ಅಸ್ಮತ್ ಶಾಸ್ತ್ರವಿರುದ್ಧಂ ಅತ ಏವ ನ ವಿಶ್ವಸ್ಯಾಮಿ ಇತಿ ಕೇವಲಂ ಶ್ರುತ್ವಾ ಪರೀಕ್ಷಾರ್ಥಂ ಶ್ರುತ್ವಾ ಕೇವಲಂ ಪರೀಕ್ಷಾರ್ಥ ಪೂರ್ವಪಕ್ಷವತ್ ಅನ್ಯಪಕ್ಷವತ್। ಪೂರ್ವಪಕ್ಷ ಇತ್ಯುಕ್ತೆ ಅನ್ಯಪಕ್ಷಂ ಪಠಾಮಿ ಇತಿ। ಅನ್ಯಪಕ್ಷಮೇವ ಪಠಾಮಿ ನ ತು ಅಸ್ಮದೀಯಪಕ್ಷಃ ಇತಿ ನ ಪಠೇತ್। ಅತ್ರ ಸಂಭಾಷಣದರ್ಶನಂ ನ ಕುರ್ಯಾದಿತಿ ಅಸ್ಯ ವಿಸ್ತರೇಣ ವದಾಮಿ। ಸಂಭಾಷಣಂ ನ ಕುರ್ಯಾದಿತ್ಯುಕ್ತೆ ಕೋ ಅರ್ಥಃ? ते यान् विषयान् वदन्ति अस्मत् शास्त्रविरुद्धं धर्मविरुद्धं ज्ञानविरुद्धं भक्तिविरुद्धं यद्यद् वदन्ति तत्सर्वम् आसुरसिद्धान्तः इति, आसुरपक्षः इति पूर्वपक्षवत्वा अन्यपक्षवद्वा पठेत्, न तु अस्मत् पक्षवत् न पठेत्। तथा चर्चामपि न कुर्यात्। श्रद्धया आदरपूर्वकं सम्भाषणं न कुर्यात्। तत् विषये आदरं न कुर्यात्। अधुना भेदः अवगतः। तेषाम् अभिप्रायः अन्यस्य अभिप्रायवत् पठेत्। अन्यस्य अभिप्रायः इत्युक्ते अस्मत् शास्त्रमिति श्रद्धया भक्त्या न पठन्ति, केवलं ज्ञानार्थं पठन्ति। ज्ञानार्थम् इत्युक्ते ओहो तेषां पक्षः एवमस्ति, यद्यपि न शास्त्रसम्मतः तथापि अस्तु नाम इति केवलं परपक्षज्ञानाय पठ्यते, न तु आचरणीय स्वपक्षतया स्वधर्मतया न पठ्यते। तैः सह यदि चर्चां कुर्मश्चेत् एते लौकिकाः आसुरधर्मम् उपदिशन्ति, आसुरपक्षमेव वदन्ति इति केवलं लौकिकज्ञानाय भाषणे न दोषः। किन्तु अस्मत् पक्षत् आधुनिकविद्यायां किं भवति, मातापितरौ
यदा बालान् विद्यालयं प्रेषयन्ति तत्र ते श्रद्धया भक्त्या एव तत् विद्यालयोक्तं शृण्वन्ति। किन्तु धर्मविरुद्धः अयं तु अन्यपक्षः अन्यपक्षत्वेन पठनीयः इति नोपदिशन्ति, तामेव विद्यां मन्यन्ते। तत्रोक्तमेव अस्मत् संविधानोक्तमेव धर्मम् इति मन्यन्ते। अधुना उदाहरणो दत्तः मया विवाहविषये। एवं चेत् अस्मत् संविधाने बहु अस्मत् शास्त्रविरुद्धं धर्मविरुद्धं बहु अस्ति, किन्तु तत् लौकिकव्यवहारार्थमिति कृत्वा त्यजेत्, धर्मत्वेन धर्मबुद्ध्या न पश्येत्। किन्तु अस्मत् बालाः हैन्दवाः तस्मिन् धर्मबुद्ध्या विद्यां पठन्ति, विद्यां प्राप्नुवन्ति, धर्मबुद्ध्या विद्यां प्राप्नुवन्ति, सम्पादयन्ति। अत एव अस्मत् धर्मज्ञानं नास्ति, शास्त्रज्ञानं नास्ति। एकं यत्र किञ्चित् अस्ति अल्पं वा स्वल्पं वा यत्किञ्चित्, अल्पं स्वल्पम् इत्युक्ते यत्किञ्चित् इति संस्कृते उच्यते। अल्पस्वल्प इति यत् कन्नडभाषायाम् उच्यते तस्य अर्थः यत्किञ्चित् इत्युक्ते अल्पमात्रं। यत्किञ्चित् जानन्ति तदपि अवगणयन्ति, तदपि अस्मत् विद्यालयोक्तमेव श्रेष्ठं मन्यन्ते, अस्मत् सम्प्रदायोक्तं वा मातरापितृभ्याम् उक्तं वा अवगणयन्ति, अवजानन्ति। तथा न कुर्यात्, अयं महान् दोषः। अयमत्र निन्द्यते, तैः सह सम्भाषणं दर्शनं न कुर्यादिति। सम्भाषणदर्शनेन किं भवति? आधुनिक टीवी मध्ये चर्चा भवति, अस्मत् शास्त्रविषये, मन्दिरविषये, देवताविषये चर्चा, ते नास्तिकैः चर्चा क्रियते। विष्णुं निन्दित्वा यत् न्यायमूर्तिना, प्रधानन्यायमूर्तिना उक्तं तत्र को दोषः इति चर्चा भवति। देवतानिन्दा न कार्या इति शास्त्रोक्तिः। तत्र तु न्यायमूर्तिना न वक्तव्यं, कुत इति चेत् तत् सम्बन्धो नास्ति, अप्रासङ्गिकः, स प्रसङ्गो नास्ति। अप्रासङ्गिकं किमर्थं वदेत्? अप्रासङ्गिकमेव खलु। तत् न्यायमूर्तिना उक्तं जानासि? तत् अप्रासङ्गिकम्। एवम् अप्रासङ्गिकं अस्मत् न्यायमूर्ति सर्वश्रेष्ठः, पूजनीयः, आदरणीयः, अत एव तैरुक्तं न निन्दितव्यम् इति। तत्र पश्य, अप्रासङ्गिकं लौकिकः सः, स लौकिकः लौकिकविषयमेव प्रतिपादयेत्, अस्मत् धर्मविषयं, शास्त्रविषयं स निन्दति, अस्मत् शास्त्राणि निन्दति, अस्मत् देवान् निन्दति, अस्मत् सम्प्रदायान् निन्दति, द्वेष्टि च। तादृशद्वेषी निन्दकः अस्मत् प्रसङ्गे न सत्यपि, प्रसङ्गे असत्यपि, प्रसङ्गो नास्ति तत्र, तथापि अप्रसङ्गे अपि किमर्थं तं विषयमानीय निन्देत्? तस्मिन् विषये आदरं न कुर्यात्। तैः कृत अस्मद्देवता निन्दायाम् आदरं न कुर्यात्। अहं न स न्यायमूर्तिः आदरणीयः लौकिकविषये, न तु धर्मविषये। एवम् अस्मद्धर्मविषये अन्यैः सह सम्भाषणं न कुर्यादित्युक्ते तैरुक्तविषयेषु आदरं न कुर्यात्। अस्मत् विद्यालये प्रोक्ताः अस्मत् प्रशासनमित्युक्ते गवर्नमेंट, प्रशासनेन प्रोक्तविषयाः ये अस्मत् धर्मविरुद्धं शास्त्रविरुद्धं भवन्ति तेषु विषयेषु आदरं न कुर्यात्। ते लौकिकाः, न जानन्ति, अप्रासङ्गिकतया यत्किञ्चित् वदन्ति इति उपेक्षेत। तेषाम् उपेक्षां कुर्यात्, न तु आदरबुद्ध्या पश्येत् इत्यर्थः। आदरबुद्ध्या न पश्येत्, सम्भाषणं न कुर्यादित्युक्ते परपक्षत्वेन पूर्वपक्षत्वेन पश्येत्। मरिगे इदे अल्लवे ಇನ್ನೇನು ಮಾಡಬೇಕು? ನಾನು एवम् अर्थं करोमि। अस्मत् हिन्दूनाम् एतद् ज्ञानं नास्ति। धर्मः श्रेष्ठः, किन्तु धर्मविरुद्धं
केचन अज्ञाततया वदन्ति, अजानन् वदन्ति, केचन बुद्धिपूर्वकं द्वेषेण निन्दाबुद्ध्या वदन्ति। सी ते अज्ञाततया वदन्ति चेत् उपेक्षा कर्तुं शक्यते, किन्तु निन्दाबुद्ध्या वदन्ति ते तु आदरणीयाः। समाजदृष्ट्या ते लौकिकजीवने व्यवहारदृष्ट्या ते आदरणीयाः एव निन्दां कुर्वन्ति, कंसवत् रावणवत्। विभीषणस्य पूज्यः आदरणीयः रावणः स्वयम् अधर्ममाचरति, न केवलम् अधर्ममाचरति, विभीषणमपि स्वकनीयांसं भ्रातरमपि स्वकृत्यं समर्थनीयम् इति वदति, विभीषणेनापि समर्थनीयम् इति वदति। तदा किं कुर्यात्? न भाषेत, रावणेन न भाषेत, विभीषणः रावणेन न सम्भाषेत, तेन सम्भाषणं न कुर्यात्। कुतः? धर्मं न शृणोति। कंसः अस्ति, दुर्योधनः अस्ति, किं कुर्यात् तैः सह? दुर्योधनः, कंसादयः, रावणादयः श्रद्धाभक्तिरहिताः, धर्मे उपासने श्रद्धाभक्तिरहिताः आसुराः नास्तिकाः सन्ति, अस्मत् शास्त्रविरुद्धं ब्रुवन्ति। तत्र किं कुर्यं? तैः सह श्रद्धया विनयेन आदरपूर्वकं सत्साङ्गत्यबुद्ध्या श्रवणं न कुर्यात्। तैः सह सत्साङ्गत्यबुद्ध्या श्रवणं न कुर्यात्। यावदपेक्षितं तावत् किञ्चित् तिष्ठ, स कोलाहलो गच्छेत्। ಅಂದರೆ ಯಾವದಪೇಕ್ಷಿತಂ ತಾವದೇವ, ಯಾವತ್ತು ವ್ಯವಹಾರಾಯ ಅಪೇಕ್ಷಿತಂ ತಾವದೇವ ಸಂಭಾಷೇತ, ನತು ಗಂಭೀರತೆಯ ನ ಪರಿಗಣ್ಯೇತ, ನ ಪರಿಗಣಯೇತ್ ತೇಷಾಂ ವಿಷಯಾನ್, ಪರಪಕ್ಷತೆಯ ಶೃಣುಯಾತ್. ಸಂಭಾಷೇತ ಇತ್ಯುಕ್ತೆ ಏವಂ न पश्येदित्युक्ते बुद्धिपूर्वकं तस्य दर्शनार्थं न गच्छेत्। ओ अयं दर्शनीयः इति। दर्शनीयः इत्युक्ते दर्शनीयं जानासि, वर्त् मीटिंग, ಅವರನ್ನು ಭೇಟಿ ಮಾಡಬೇಕು ಎಂದು ದರ್ಶನೀಯಃ ಇತಿ ನ ಗಚ್ಚೇತ್. ಯದಿ ಪ್ರಸಂಗವಶಾತ್ ಅನ್ಯಪ್ರಸಂಗವಶಾತ್ ಮಾರ್ಗೆ ಆಯಾತಿ ಚೇತ್ ಭಾಷತೆ, ಲೌಕಿಕವಿಷಯಂ ಭಾಷತೆ. प्रसंगवशात् आयाति चेत्, प्रसंगवशात् दर्शनं भवति चेत् न दोषाय, किन्तु बुद्धिपूर्वकं स दर्शनीयः, तैः सह संगतिर्प्रापनीया इति संगार्थं न गच्छेत्, सत्संगार्थं न गच्छेत्, उत्तमशास्त्रविषयार्थं न गच्छेत्, बहिष्कारं कुर्यात्। शास्त्रविषयेषु धर्मविषये बहिष्कारं कुर्यात्. मृग अंते इष्टे अल्वे? कुतः? यदि श्रद्धया आदरबुद्ध्या गच्छति, तेषां वचनानि पुनः पुनः शृणोति, अस्मत् संस्कारो नश्यति, अस्मत् बुद्धिरपि विचलिता भवति, अयुक्त शास्त्रविरुद्ध भावाः एव मनसि प्रादुर्भवन्ति, आहिता भवन्ति। अतएव तं बुद्धौ न स्थापयेत्, बुद्धौ न आरोहयेत्। बुद्ध्यारोहः is used for understanding only. उपेक्षां कुर्यादेव, बुद्धौ न स्थापयेत्, परपक्षत्वेन शृणुयादित्येव अर्थः। अतएव अत्र तैः सह सम्भाषणं न कुर्यात्, तस्य दर्शनमपि सम्भाषणदर्शन स्पर्शन भोजनादिकं। यदि व्यवहारः दीर्घकालव्यवहारः, सर्वांगेन व्यवहारो न कुर्यात्, यावत् बाह्यव्यवहाराय अपेक्षितः तावदेव। यदि सर्वांगेन श्रद्धया आदरपूर्वकं व्यवहरति, सर्वांगेन इत्युक्ते शास्त्रीयकर्मसु पवित्रकर्माणि नाचरेत् तैः सह, पवित्रकर्माणि, शास्त्रकर्माणि, शास्त्रविद्या, कर्म धर्म विषये
तैः सह सम्पर्कं न कुर्यात्, धर्मविषये सम्पर्कं न कुर्यात्, धर्मकार्येषु तान् नाह्वयेत्, धर्मकार्येषु तान् नाह्वयेत्। यदि ते आह्वयन्ति तत्र न गच्छेत्, गच्छति चेत् यावद् व्यवहारं मुखं दर्शयित्वा आगच्छेत्, तत्रैव दीर्घं न तिष्ठेत्, तैः सह न सम्भाषेत, तैरुक्तं न शृणुयात्। यदि अनिवार्यतया गन्तव्यं भवति, विभीषणः यथा रावणम् आदरं करोति तदा मुखं दर्शयित्वा आगच्छेत्, तत्र दीर्घकालं न तिष्ठेत्, सभायां नोपविशेत्, रावणस्य सभायां नोपविशेत्। कुतः? असुरः, भावे असुरः, अधर्ममेव धर्मं मन्यते, अधर्ममेव धर्मं मन्यते, अधर्ममेव समर्थयति। न केवलं स्वयं समर्थयति आचरति, विभीषणमपि समर्थनाय प्रेरयति, आचरणाय प्रेरयति। तादृशं न कुर्यात्, न शृणुयात्, न आचरेत्, न समर्थयेत्, न शृणुयात्, न समर्थयेत्, न आचरेत्, परपक्षत्वेन उपेक्षां कुर्यात्, पूर्वपक्षत्वेन उपेक्षां कुर्यात्। सम्भाषणदर्शनादिभिः न संसृजेत्, तत् संसर्गे पाप्मना संसर्गः कृतो भवति। यावदपेक्षितं तावदेव कुर्यात्, व्यवहाराय अपेक्षितं, न तु अस्मत् ज्ञानाय अपेक्षितं, धर्माय अनपेक्षितं। हलो, धर्माचरणाय अनपेक्षितं, किन्तु व्यवहाराय अपेक्षितम्। आपत्काले व्यवहारः, आपत्काले व्यवहारवत् कुर्यात्, आपत्काले व्यवहारवत् कुर्यात्, आदरपूर्वकं श्रद्धापूर्वकं तैः सह संसर्गं न कुर्यात्। प्रयाणकाले रेलयानेन वा पट्टयानेन वा अथवा केनचित् अन्येन यानेन गच्छति चेत् ते तत्र उपस्थिताः सन्ति, पार्श्वे स्थिताः सन्ति चेत् तत् मुख्यविषयं धर्मविषयं तैः सह न भाषेत, लौकिकविषयमेव भाषेत। यदि धर्मविषयं निन्दति चेत् ततो निर्गच्छेत्, ततो अन्यत्र गच्छेत्। श्रोत्रे पिधाय इति शास्त्रं ब्रूते। श्रोत्रे पिधाय इत्युक्ते कर्णं पिधाय, कर्णं पिधाय अन्यत्र गच्छेत् न शृणुयात्। अथवा आधुनिककाले न शृणुयात् इत्युक्ते अन्यत्र गत्य इत्युक्ते अन्यत्र गन्तुं न शक्यते चेत् ते एव सूचयितव्याः, इमं विषयं त्यक्त्वा अन्यं वदतु, विषयमिमं त्यजतु, विषयमिमं जहि, विषयमिमं विहाय अन्यं किमपि ब्रवीतु, एतद् विहाय एतं विषये मा संवदिष्टाः, అంటే మా సంవదిష్టాः, సంవాదం మా కురు अस्मिन् विषये संवादं मा कुरु, त्यज इत्युक्त्वा अन्यविषये एव, लौकिकविषये नैव, विषये एव प्रेरयेतु वदितुं, किन्तु धर्मविषयं वा न शृणुयात्। ಅಂದರೆ ಸ್ವವಿಷಯೇ ಸ್ವಧರ್ಮವಿಷಯೇ ದೃಢಂ ತಿಷ್ಠೇತ್। ಆಹಾರವಿಷಯೇಪಿ अस्मत् आहारपानविषयेपि आग्रहं करोति चेदपि, आह्वयति चेदपि न आहारं न गृह्णीयात्, वस्त्रमपि ಅಂದರೆ यदपि शास्त्रनिषिद्धं शास्त्रनिषिद्धाय प्रेरयति चेत् न कुर्यात्। शास्त्रनिषिद्धकर्मणः आचरणे आहारविहार वस्त्रादि विषये यदि शास्त्रनिषिद्धकर्म आचरणे यदि प्रेरयति चेत्, आज्ञां ददाति चेदपि उपेक्षेत, न कुर्यात्। तैः सह संव्यवहारः इति को अर्थः? तैः सह व्यवहारं न कुर्यात् इत्युक्ते व्यवहारेण किं भवति? कदाचित् ते किं कुर्वन्ति, धनं ददति, किन्तु तेषां धनम् अन्यायेन अर्जितम्, अन्यायेन उपार्जितं धनं, परपीडापूर्वकम् अन्यायेन उपार्जितं धनं दक्षिणारूपेण न गृह्णीयात्। दक्षिणारूपेण दानरूपेण गृह्णाति चेत्, दानरूपेण दक्षिणारूपेण अथवा भोजनमपि ददाति चेत्, पापं कृत्वा सम्पादितम् अन्नं तत् पापं वहति।
अन्नं वा वस्त्रं वा यदपि दानरूपेण भोजनरूपेण गृह्णाति तन्मूलकं तस्य पापम् आयाति। यदि किमपि कार्यं कृत्वा तस्य वेतनत्वेन गृह्णाति, कार्यं कृत्वा वेतनत्वेन गृह्णाति, अथवा किमुच्यते धनं दत्वा किमपि क्रीणाति, क्रीणाति, अवगतं? यदि क्रीणाति अथवा कार्यं कृत्वा वेतनत्वेन प्राप्नोति अथवा धनं दत्वा क्रीणाति, न दोषः। कुतः? तदर्थं धनं दत्वा गृहीतं। यदि पापं तेन कृतं चेत् तत् पदार्थमूलकं पापं नायाति। यद्यपि स पापी भवेत्, किन्तु धनं दत्वा गृहीतं, धनं दत्वा निःशुल्कं गृहीतम् इत्युक्ते दानं दक्षिणा भोजनादिकं, दानदक्षिणभोजनादिकं रूपेण पापमायाति। व्यवहारं कुर्यात्। व्यवहारम् इत्युक्ते कर्म कृत्वा वेतनलाभः, वेतनप्राप्तिः, कर्म कृत्वा वेतनप्राप्तिः, अथवा धनं दत्वा पदार्थस्य क्रयणं वा। तत्र लौकिकव्यवहारो अस्ति, पापसम्पर्को नास्ति, पापसंसर्गो न भवति। पापसंसर्गः कदा भवति? अतिथिं भोजयेत्, आपत्काले गृह्णीयात्, आपत्काले ग्रहीतुं शक्यते। श्रीकृष्णः दौत्याय दूतः सन् गच्छति, दुर्योधनं पाण्डवानां दूतः सन् गच्छति। तत्र सम्प्राप्ते सति, हस्तिनापुरं सम्प्राप्ते सति आदौ गत्वा अहम् आगतोऽस्मि, श्वः सभायां भाषिष्ये इति वदति। तदा दुर्योधनः आगत्य स्वगृहम् आहूय, मम गृहे एव बस, अत्र सर्वविधसौकर्यपूर्वकं तव निवासाय व्यवस्थां करोमि, भोजनमपि अस्मद्गृहे कुरु इति ब्रूते। तदैव दूरात् प्रयाणं कृत्वा आगतः श्रीकृष्णः, दूरात् बहुदूरं प्रयाणं कृत्वा सम्प्राप्तः श्रीकृष्णो भूते तत्र अत्र पश्य, भोजनं कारणद्वयात् भोजनं गृह्यते। अन्यैः दत्तं भोजनं कारणद्वयात् गृह्यते। एकं उक्तं किं मया इतत् पूर्वं? एतत् महाभारते अस्ति एवं। कारणद्वयात् अन्यैर्दत्तं भोजनं स्वीक्रियते। एकम् अत्यन्तक्षुधितः गत्यन्तरं नास्ति, अन्यत्र भोजनं न लभ्यते, अन्यत्र भोजनं न लभ्यते, अत्यन्तक्षुधितः भोजनम् अन्यत्र। एतद् आपत्कालः, अयम् आपत्कालः, तदा आपत्काले ग्रहीतुं शक्यते। द्वितीयञ्च प्रीत्या दीयते चेत्, धर्मबुद्ध्या दीयते चेत् ग्रहीतुं शक्यते। श्रीकृष्णः ब्रूते, नाहं क्षुधितः, गत्यन्तरहीनः, आपत्काले नास्मि, अत एव प्रथमकारणं। द्वितीयं च त्वं प्रीत्या न ददासि, अत एव न गृह्णामि इति साक्षादेव अवोचत्। प्रीत्या त्वं न ददासि, अत एव न गृह्णामि, अहं विदुरस्य गृहे वसिष्यामि इति विदुरगृहं गच्छति। अत्र भोजनं तु अत एव भोजनार्थम्, अत एव पूर्वकाले पापिनां गृहात् पापिनाम् अन्नं न अश्नीयात्, पापिनाम् अन्नं न अश्नीयात्। अश्नीयात् चेत् किमपि वित्तं दत्वा अश्नीयात्। आपत्काले ग्रहीतुं शक्यते, नो चेत् दक्षिणारूपेण वा दानरूपेण वा न गृह्णीयात्। दानरूपेण गृहीते सति तस्य पापम् अवश्यम् आयाति। तदा किं कार्यं? किमपि वित्तं दद्यात्, अथवा किमपि प्रत्युपकारं कुर्यात्, अथवा किमपि प्रायश्चित्तरूपेण जपादिकं पूजादिकं कृत्वा तत् पापम् अपनयेत्। किमन्यत् कर्तुं शक्यते? अत एव दानदक्षिणादिकं जनाः पापं कृत्वा तत् पाप निवारणाय दानादिकं कुर्वन्ति। पापं कृत्वा तत् पापनिवारणाय धनादिकं ददाति अन्यस्मै, दानं कुर्वन्ति, दक्षिणां कुर्वन्ति, तदा पापमायाति।
किमपि कार्यं कृत्वा वेतनत्वेन गृह्णाति चेत् नायाति पापं। धर्मसूक्ष्मं पश्य, धर्मस्य नियमान् वदामि। आपत्काले इत्युक्ते प्रयाणं करोति, तत्र कस्यचित् मार्गे अज्ञातग्रामः अज्ञातगृहं गच्छति, तत्र अतिथिरूपेण सम्प्राप्तः, तत्र न दोषः। अत्यन्तक्षुधितोऽस्ति, अत्यन्तक्षुधितः, मार्गायासः जातः, मार्गे चलन् अस्ति, पद्भ्यां चलन् मार्गायासो अस्ति, रात्रिर्जाता, स्थानान्तरं नास्ति, अयं पुण्यात्मा वा पापात्मा वा तस्य गृहीत्वा गच्छेत्, तत्र न दोषः, आपत्काले न दोषः। किन्तु जानन्नपि आपत्कालो नास्ति, जानन्नपि असकृत् गमनं, पापिनां गृहं गमनं, तस्य भोजनस्य स्वीकारः असकृत् स्वीकारः दोषाय भवति। निरन्तरव्यवहारेण कदाचित् एकदा करोति चेत् नित्यकर्मणा स्नानसन्ध्यादिभिः, स्नानसन्ध्या जपादिभिः, पारायणादिभिः पापं नश्यति। कदाचित् कृते सति गच्छति, किन्तु असकृत् कृते सति, पुनः पुनः कृते सति तत् पापं वर्धते, दृढी भवति। तदर्थं विशेषप्रायश्चित्तं कार्यं भवति। कदाचित् अपि आपत्काले कृतं चेत् विशेषप्रायश्चित्तं कार्यं। प्रायश्चित्तम् इत्युक्ते विशेषपारायणं वा किमपि अत एव विशेषपुण्यदिनानि आयान्ति, पुण्यक्षेत्राणि गच्छन्ति, पुण्यक्षेत्रगमनं स्नानादिना तत् पापं नश्यति। विशेषमन्दिरदर्शनादिना तत् पापं विशेषपापं नश्यति। अथवा विशेष उत्सवं शिवरात्रि अथवा नवरात्रि, रामनवमी इत्यादिक विशेष उत्सवाः सन्ति। तेषु दिनेषु विशेष उत्सवम् आचरति, पूजां करोति, तत्र करोति चेदपि विशेषपापं चेत् तत्रापि नश्यति। अत एव नैमित्तिककर्मभ्यामपि ते पुण्यदिवसाः, शास्त्रोक्त अतीव अत्यन्तपुण्यदिवसाः। पुण्यदिवसेषु कृतम् अल्पपुण्येनापि महत्पापं नश्यति। प्रायश्चित्तरूपेण अल्पमपि कृतं पवित्रदिनेषु, यथा नवरात्रदिनेषु, पुण्यक्षेत्रेषु, पवित्रदेशे, पवित्रकाले, पवित्र उत्सवेषु अल्पमपि कृतं पुण्यं तत् महत्पापं नाशयति, प्रायश्चित्तं भवति। अत एव एतानि नित्यनैमित्तिककर्माणि अवश्यं कुर्यात्। कुतः? गृहस्थेन व्यवहारः अनिवार्यो भवति, दुष्टैरपि व्यवहार्यो अनिवार्यो भवति, पापिभिरपि व्यवहारो कदाचित् अनिवार्यो भवति। अत एव नित्यनैमित्तिककर्माणि गृहस्थः अवश्यम् आचरेत्। कुतः इत्युक्ते एवम् अज्ञाततया कृतं पापं नश्यति, अनिवार्यतया कृतं पापं नश्यति। अनिवार्यतया कर्तव्यं भवति कानिचन पापानि तत्र अनिवार्यतया कृतं चेत् एतादृशपुण्यकर्मभिः तत् पापं नश्यति इति। धर्मशास्त्रस्य तन्नियमं पश्य, सी दट् प्रिन्सिपल् बिहैण्ड् इट्, सी। अत एव नित्यकर्माणि स्नानमपि पुण्यकरं। किन्तु स्नानं गङ्गाजलमिति मत्वा यदपि जलं येनापि शुद्धजलेन, यदा येनापि कूपजलेन वा अथवा येन जलेन स्नानं क्रियते, तत्र गङ्गाम् आहूय तत् भक्त्या श्रद्धया मन्त्रपूर्वकं करोति चेत् तदपि गङ्गास्नानवत् पुण्यफलं भवति, पुण्यप्रदं भवति, तेनापि पापं नश्यति। अत एव स्नानमपि अस्मत्शास्त्रे उक्तं, स्नानम् आचमनं सन्ध्यादिकम् अपि पापक्षयकरमेव भवति। स्नानमपि पापक्षयकरं, पारायणादिकमपि पापक्षयकरं। न शास्त्रोक्तविधिना कुर्यात् स्नानं, नदीस्नानं पुण्यक्षेत्रस्नानमपि। अत एव ये यत्र नदी लभ्यते अवश्यं नदीस्नानं कुर्वन्ति। अस्मत् साम्प्रदायिकान् पश्यतु। यदा मणिद्राविडशास्त्री कृष्णमूर्तिशास्त्रिणः अत्र आगताः पण्डितसभायाम्, अत्र नदी अस्ति इति ज्ञाते सति ते मद्रास् नगरे वसन्ति, मद्रास् नगरे नदी नास्ति, किन्तु अत्र नदी अस्ति इति ज्ञाते सति प्रातःकाले प्रातरुत्थाय अवश्यं नदीं प्राप्ताः। न केवलं प्राप्तः, सङ्कल्पपूर्वकं कुर्यात्। अत एव कृष्णमूर्तिशास्त्रिणः किञ्चित् विलम्बो जातः। तदर्थं तत्रैव प्रतिपाल्य इत्युक्ते कालं प्रतिपाल्य, तस्य आगमनं प्रतिपाल्य सङ्कल्पार्थम् आगत्य कृष्णमूर्तिशास्त्रिणः सङ्कल्पे उक्ते सति सङ्कल्पं कृत्वा स्नानं कृतम्।
सि पंडिताः साम्प्रदायिकाः कथं कर्मसु विश्वासं कुर्वन्ति शास्त्रोक्तकर्मसु नदी लभ्ये सति संकल्पपूर्वकं शास्त्रविधिना स्नानं करोति चेत् तत् पापम् अवश्यं नाशयति मन्दिरदर्शनं प्रदक्षिणादिकं पुण्यक्षेत्रदर्शनं एतत् सर्वं पापं नाशयति पुण्यस्थानं पुण्यदेशः पुण्यकालः पुण्यकर्माणि अवश्यं कुर्यात् किमर्थमिति चेत् व्यवहारे दुर्जनैः सह सम्पर्को भवति व्यवहार इत्युक्ते अनिच्छन्नपि किमपि स्वीकर्तव्यं भवति अन्नं वा वस्त्रं वा धनं वा किमपि स्वीकर्तव्यं भवति तेन पापं जायते वेतने न दोषः क्रयणे न दोषः किन्तु दक्षिणदानरूपेण गृह्णाति चेत् पापम् आयाति तत्र पश्चात् आनन्दगिरिणा उक्तमिति मन्ये आनन्दगिरिणा अत्र वा कुत्रचित् अन्यत्र उक्तम् किमुच्यते तत् अन्नमाश्रित्य तिष्ठति इति श्लोको अस्ति स्मरसि तेन कृतं पापम् अन्नमास्य जनानां तं पापम् अन्नमाश्रित्य तिष्ठति इति स्मृतिश्लोको अस्ति अन्नमित्युक्ते भोगपदार्थः न केवलम् अन्नं यः कश्चन भोगपदार्थो अस्ति तत् भोगपदार्थमूलकं पापम् आयाति तदपि ते परपीडनया सम्पादयति चेत् यदि धर्मेण सम्पादयति चेत् न दोषः सि धर्मेण सम्पाद्य दानदक्षिणां करोति चेत् न पापं धर्मेण सम्पाद्य दानं वा करोति चेत् न दोषाय दानं वा दक्षिणां वा धार्मिकः सज्जनः स्वयं परपीडाम् अकृत्वा धर्ममार्गेण सम्पाद्य ददाति चेत् न दोषः किन्तु पापं कृत्वा परपीडां कृत्वा वञ्चनया परवञ्चनया परपीडनया सम्पाद्य तद् ददाति चेत् दोषो भवति तस्य पीडा परपीडा आयाति परपीडा इत्युक्ते पापम् आयाति पश्यसि इवन् धर्मशास्त्रेपि लाजिक् अस्ति देयर इस् सम् प्रिन्सिपल् इन् इट् प्रसंगो आयातः इति किमपि भूतं समयो जातः प्रसंगे सति तत्र किमपि धर्मविषयमपि ब्रूवः अतः आगामि श्लोके नास्ति उपासनमेव अस्ति अत्र धर्मविषयो आगतः इति उक्तम् धर्मशास्त्रं पृथक् पठनापेक्षया धर्मशास्त्रविषयाः अपि प्रस्थानत्रयीभाष्येषु आयान्ति तत्र यत्र आयान्ति तत् विस्तरेण व्याख्यानसहितं पठ्यते चेत् धर्मशास्त्रज्ञानमपि भवति धर्मशास्त्रज्ञानं भवति एव अत एव सज्जनेभ्यः दानदक्षिणां गृह्णीयात् धर्मात्मभ्यः धर्मिभ्यः गृहीते सति स स्वयं पीडां न करोति स्वधर्मेणैव सम्पादयति यदि तादृशं ददाति चेत् न दोषाय ग्रहीतुं शक्यते किन्तु परपीडां कृत्वा आनयति चेत् अवश्यं तत् पापं गेट्स् ट्रान्स्फर्ड् आयतप टैम् आयतु ओम शांति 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 हरि ओम श्री गुरुभ्यो नमः हरि ओम।